भविष्यपुराणम् उत्तरपर्व अष्टाविंशत्यधिकशततमोऽध्यायः वृक्षोद्यापनविधिवर्णनम्। युधिष्ठिरोवाच वृक्षारोपणमाहात्म्यं वद देवकीनन्दन उद्यापनविधिं चैव स रहस्यं समासतः। श्रीकृष्ण उवाच वरं भूमिरुहा पञ्च नगकाष्ठरुहा दश पत्रैः पुष्पैः फलैर्मूलैः कुर्वन्ति पितृतर्पणम् बहुभिर्मृतकिञ्जातैः पुत्रैर्धर्मार्थवर्जितैः वरमेक्ये पतितरोर्यत्र विश्रमते जनः प्राणिन प्रीणयन्ति स्म छायावल्कलपल्लवैः घनच्छदा सुतरवा पुष्पैर्देवान् फलैः पितॄन् पुष्पपत्रफलच्छाया मूलवल्कलधारुभिः धन्यमैरुह येषां विफलायान्ति नार्थिनः पुत्रसंवत्सरस्यान्ते श्राद्धं कुर्वन्ति मानवा प्रत्यहं पादपापुष्टिं श्रेयोर्थं जनयन्ति न तत्करोत्यग्निहोत्रं सुखं यद्योषितः सुतः यत्करोत्ये घनच्छायः पादपपथिरोपितः सच्छाया च सपुष्पा च सफला वृक्षवाटिका कुलयोषेव भवति भर्तृलोकद्वयानुगा अशोकफलावकरां तिलकालङ्कृताननां सर्वोपभोगवेश्येव वाटिकारसिका सदा सतीर्थी भवति सदा दानं प्रयच्छति सदा यज्ञं स यजते योरोपयति पादपम् अश्वत्थमेकं पिचुमन्दमेकं न्यग्रोधमेकं दशचिञ्चणिकान् कपित्थबिल्वामलकित्रयं च पञ्चाम्रवापि नरकं न पश्येत् पुष्पोपगन्धाढ्ये फलोपगन्धं यः पादपं स्पर्शयते द्विजाय सस्त्रीसमृद्धं बहुरत्नपूर्णं लभेद्विमानप्रतिमं गृहं वै प्रतिश्रयाश्रान्तसमाश्रयत्वात् समीहितं तत्र फलं बुभुक्षोः अपत्यमेकं परलोकहेतोर्विमृश्यतां किं तरवो नरोपिताः नक्कानिता पुष्करिण्योरोपिता न महीरुहाः मातुर्यौवनचौरेण तेन जातेन किं कृतं छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलन्ति च परार्थेषु न स्वार्थेषु महाद्रुमाः अतः परं प्रवक्ष्यामि वृक्षस्योद्यापने विधिं सर्वपापप्रशमनं सर्वकीर्तिविवर्धनम्। अपुत्रय पुरापार्थ पार्वत्या मन्दराचले शोकशमनः पुत्रत्वे परिकल्पितः जातकर्मादिकास्तस्य या क्रिया किल बुद्धिमन् चरकात्रिपुराणोक्तास्ता शृणुष्व युधिष्ठिर
ततो मूले घनदलो वल्गुच्चायाङ्गपल्लवः शीतवाता तपसः संस्कार्यस्तरुणस्तरुः स्त्रीनाम कण्टके कुब्ज कीटवृश्चिककोटरः नोद्याप्यपादपपार्थ शिष्टानां यो न सम्मतः आलवाले सुविहिते शुभे बद्धचतुष्किके शोधयित्वा तमुद्देशं सुगुप्तं कारयेत्ततः सदैवोद्यापनं पार्थ पादपानां प्रशस्यते शुभेह्नि विप्रकथिते ग्रहनक्षत्रसंयुते पताकालङ्कृतं वृक्षं पूर्वेद्युरधिवसयेत् रक्तवस्त्रे समाच्छाद्य रक्तसूत्रेण वेष्टयेत् पिष्टात्तकेनावकिरेत् सर्वौषध्या च पादपं स्थापयेत् पूर्णकलशांश्चतुर्दिक्षु विचक्षणः पल्लवालङ्कृतमुखान् सितचन्दनचर्चितान् सितवासो युगच्छन्नान् सकलान् रत्नगर्भिणः पताकालङ्कृता सर्वे कार्यास्तत्सन्निधौ द्रुमाः मूलविन्यस्तकलशा रक्तसूत्रावगुण्ठिताः रक्तपीतसिताच्चादैश्चर्चिता सुमनोहरैः कलधौतमयान्यत्र फलानि 10 5 वा ताम्रपात्र्यां सबीजानि सरलान्यधिवासयेत् तूर्यमङ्गलघोषेण चतुर्दिक्षु क्षिपेत् बलिम् इन्द्रादिलोकपालेभ्यो भूतेभ्यो मन्त्रविद्गुरुः ततः प्रभाते विमले कुण्डं कृत्वा समेखलम् ग्रहयज्ञविधानेन शान्तिकर्म समारभेत् सुवर्णालङ्कृतान् कृत्वा ब्राह्मणान् वेदपारगान् चतुरोष्ठो यथाशक्त्या वासोभिरभिपूजयेत् तिलाज्येन च होमस्य तुष्टिपुष्टिकरः सदा मातरं स्थापयित्वाग्रे पूजयेत् कुसुमक्षतैः श्रपयित्वा चरुं सम्यक् पायसाद्य परिप्लुतम् होमादौ जातकर्मादि गोदानं यावदेवत् पादपं स्नापयित्वा तु समन्त्रैस्तीर्थवारिभिः जातकं नामकरणम् अन्नप्राशनमेव च सुवर्णसूच्य कुर्वीत कर्णवेदं विधानवेत् जातरूपक्षुरेणात्र चूडाकार्या यथाक्रमं भद्नीयान् मेखलां मौञ्जीं वासश्च परिधापयेत् यजमानस्ततः स्नातः शुक्लाम्बरधरः शुचिः पुष्पाञ्जलिः समभ्येत्य मन्त्रमेतमुदीरयेत् एषा किन शिखरिणां शिरसा विभूषा नन्दनादिषु वनेषु कृतप्रतिष्ठाः एकामदासुरनरोरगकिन्नराणां ते मे न तस्य दुरितार्ते हरा भवन्तो एतैर्द्विजैर्विधिवरप्रहुतो हुताशः पश्यत्य सा वहिमदीधितिरम्बरस्थः त्वं वृक्षपुत्रपरिकल्पनया वृतोऽसि
कार्यं सदैव भवता मम पुत्रकार्यम् इत्येवमुक्त्वा तं वृक्षं लालयित्वा पुनः पुनः घृतपात्रे स्ववदनं दृष्ट्वा शेषमुदीरयेत्। अंगादंगात् संभवसे हृदयादभिजायसे आत्मा वै पुत्रनामासि सज्जीव शरदशतम्। ब्राह्मणानां ततो देया दक्षिणा हृष्टमानसैः स्थापकाय शुभां धेनुं दत्त्वा कुर्यान्महोत्सवम्। दीनानाथ जनानां च भोजनं चानिवारितम् इतरेषां प्रदातव्यं सन्तुष्टेन सुरासवम्। ज्ञाते बन्धुजनैः सार्धं स्वयं भुञ्जीत कामतः प्रेष्य कर्मकरा सर्वे पूजनीया स्वशक्तितः। य एवं करोते पार्थ वृक्षाणां महदुत्सवं सर्वकामानवाप्नोति इह लोके परत्र च। पुत्रैर्विना शुभगतिर्न भवेन्नराणां दुष्पुत्रकैरिति ततो भयलोकनाशः। एतद्विचार्य सुधिया परिपाल्य वृक्षान् पुत्रा पुराणविधिना परिकल्पनीया। पुत्रा पुराणविधिना परिकल्पनीया इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे वृक्षोद्यापनविधिवर्णनं नामाष्टाविंशत्युत्तरशततमोऽध्यायः।